हरिः ओम आत्मा भिन्नशिवाकारं चिदानन्दघनं गुहं प्रकाशं विमलं शान्तं ब्रह्मण्यं समुपास्महे। या माता गुरुरूपेण भाति अस्मत्हृदयाम्बुजे प्रकाशरूपिणे देव्यै नमस्तस्यै नमो नमः। पुरस्तात् पार्श्वयोः पृष्ठे नमस्कुर्यामि उपरि अधः सदा मच्चित्तरूपेण विधेहि भगदासनं। नमः सभायै। प्रथमतया इदानीं मम प्रथम अवकाशः, तस्मात् नमः सर्वेभ्यः। यथातीतं यथामति पारायणविषये पारायणक्रमेषु श्रीविद्या उपासना क्रमेण पारायणस्य पूर्वं नित्य आह्निकप्रकरणात् आरभ्य यथाधीतं यथामति संग्रहेण वक्तुम् अहम् उत्साहे। इह खलु निखिलः अपि जनाः सुखं सम्पादयिष्यति, दुःखं च परिजिहीर्षति। यतते च तथा सुखप्राप्त्यै दुःखप्रहरणाय च। परन्तु सुखं कुत्र कः, आनन्दं कुत्र कः इति ज्ञानेन विना अटन्ति। आत्यन्तिके द्वे अप्येते न सिद्ध्येतामृते ब्रह्म आत्मैक्यज्ञानात्। तस्य तु अवाप्तेः अन्तरङ्गसाधनेषु उपायेषु प्राधान्यम् आवहति भुक्तिमुक्तिप्रदत्वेन प्रथिता त्रयी सारभूता श्रीविद्या। सत्येवम् उपास्तेः एतस्य वैदिकत्वे विवदन्ते केचित्। ते हि शाक्तः शाक्त इति श्रीविद्योपासकात् बिभ्यति, द्विषन्ति अपि च। तान् पृच्छामः। द्विषन्ति वैदिकाः वा? केचित्। तान् पृच्छामः वयं, को हि नाम द्विजवरः न शाक्तः यः प्रत्यहं प्रतिदिनं त्रिवेलायां सन्ध्याम् उपास्ते। वेदाः तु अनन्ताः। ज्ञानकलावतारेण व्यासेन विभागस्य अनन्तरं वेदाः त्रयः अभवत्। तेषां विनियोगाणाम् अथर्वणः इति शाखां भगवान् व्यासः कृतवान्। सर्वेषु वेदेषु छेदवति, सर्वेषु वेदेषु एकमेव मन्त्रः शिखास्थानेषु प्रकाशते। गायन्तं त्रायति गायत्री इति। किं गायत्री न शक्तिः सावित्री सरस्वती वा? इदानीं सर्वेषां महोदयानां महर्षितुल्यैः सर्वमेव ज्ञातं शुद्धवैदिकविषये इदानीं सविता एव देवता। परन्तु ध्यान आवाहन न्यास उपस्थानेषु विषये स्त्रीत्वमेव खलु आलम्बनं सुलभतरः अस्ति। प्रतितयशसः कवयः किं न देव्युपासकाः स्मरत तावत् कविकुलं मूर्धन्यं कालिदासं मूकं वा अप्पय्यदीक्षितेन्द्रं नीलकण्ठदीक्षितम् अस्माकं ज्ञानानन्दनाथम् अमृतानन्दनाथं वा आचार्य आदिशङ्करभगवत्पादाः सौन्दर्यलहर्यां कम् अपरम् आशयम् आविष्कृते श्रीविद्यायाः पारम्यादृते खलु श्रीविद्याया वैदिकता संक्षेपेण इत्थम् उपपादयितुं शक्या। अग्निमेळे इति ऋग्वेदस्यादिरकारः, इषेत्वेति यजुर्वेदस्यादिलिकारः, उभयोः मेलने एकारः सम्पद्यते इति सुस्पष्टम्। तत्पूर्वम् अग्नायाः वीतये इति सामवेदस्य आदिभूतम् अकारं निवेश्य सन्धौपि कृते बिन्दुरहितं वाग्भवबीजं सम्पद्यते। वाग्भवबीजं तु श्रीविद्यामन्त्रेषु श्रेष्ठभूतकाव्यविद्यायाः प्रथमकूटस्य मूलमेव। अय्यायिडं तदेव बिन्दुरहितम्। आम् ऐ आगम
आ ए ऐ अनुसार एकं सन्धिमस्ति सवर्णदीर्घसन्धिविषये एकम् अस्ति सन्धिं कृत्वा भोः क्रमः मास्तु इदानीं तेषां व्याख्यानरीत्या यच्च सः स्वीक्रियते आ ए इति सवर्णदीर्घसन्धि इति उच्यते इदानीं सामवेदः पूर्वो वा ऋग्वेदः पूर्वो वा कथं तर्हि सामवेदः वदामः प्रमाणमस्ति वाग्भवबीजं तु बालात्रिपुरसुन्दरी मन्त्रस्य अपि प्रथमबीजमेव तत्सिद्धिं श्रीविद्याया त्रयीमयत्वम् अहं प्रमाणं द्रक्ष्यामि एकं सकलवैदिकैः अभ्यर्हितायाः श्रीविद्यायाः सपर्याक्रमः सम्यक् निरूपि पूर्वेषु अनेकेषु सपर्याग्रन्थेषु अहम् अद्य प्रस्तावः पारायणक्रमः परन्तु पारायणक्रमस्य पूर्वं नित्य अनुष्ठाने अहं किञ्चित् यथावकाशं द्रक्ष्यामः अत्र एकः प्रश्नः पारायणक्रमः इत्युक्ते पूजाक्रमः अन्यः पारायणक्रमः अन्यः अहम् उक्तम् अहं वक्ष्यामि श्रीविद्या उपासनामार्गे प्रधानतया प्रकरणानि 4 सन्ति प्रथमप्रकरणः आह्निकप्रकरणम् इति द्वितीयप्रकरणम् इति सपर्याप्रकरणम् इति उच्यते तृतीयप्रकरणः पुरस्सरणप्रकरणः चतुर्थप्रकरणः स्तोत्रप्रकरणम् इति विभज्यते इदानीं नित्यान्निकं नाम प्रथमक्रमेषु काल्यकृत्यमारभ्य नक्तं शयनगमनावधि श्रीविद्योपासकेन बहूनि कर्माणि सन्ति ये तु कृतेष्वेव सपर्या पुष्कला सम्पद्येत आह्निकस्य सर्वप्रथमतः शयनात् उत्थानसमये एव मञ्चेऽपि गुरुध्यानं कर्तव्यम् पश्चात् गुरुपादुकां ध्यात्वा दिव्यमङ्गलाध्यानं रश्मिमालाम् अजपासमर्पणम् इति कृत्वा तत्पश्चात् स्नानं करणीयम् इति उपागमः स्नानात् पूर्वमपि स्नानात् परमपि च अजपासमर्पणीयं कर्तुं शक्यते स्नानानन्तरं विशेषः तथा सन्ध्योपास्तौ अपि सर्वैः विप्रैः पूर्वं वैदिकसन्ध्यां करणीयं तत्पश्चादेव तान्त्रिकसन्ध्यां कर्तुं शक्नुवन्तः इति विधिवाक्यानुसारेण तान्त्रिकीः सन्ध्या चतुष्कृत्व उपास्या प्रातः मध्याह्ने सायं पूर्वरात्रे च सायम् इति चेत् सूर्य अस्तमनात् पूर्वं पूर्वरात्रे तु रात्रौ 10 खण्डः 10:30 तत्पूर्वम् इति पूर्वरात्रिः पारायणक्रमेषु एकभोगः नित्य अनुष्ठाने आह्निकप्रकरणे अस्ति एकमेव प्रकरणः पारायणक्रमेषु स्तोत्रक्रमेषु अस्ति प्रकरणं प्रकरणम् आह्निकप्रकरणं बहु संक्षेपेण बहु संग्रहेण अपि विवृतमस्ति अधुना इदानीम् अग्रिमं प्रकरणं सपर्याप्रकरणं द्रक्ष्यामः सपर्यायाः प्रधानं पूजा परन्तु तावता न अलम् बृहन्नवावरणपूजा लघुसपर्यापूजनं च अस्मात् परमगुरुभिः चिदानन्दनाथार्यैः विशेषेण बहूनि ग्रन्थानि कृतवन्तः तस्य सङ्कलनं पुस्तके अपि अस्मिन् मण्डले अनुष्ठायामपि विराजते अस्मत् सूरिभिः केचित् प्रकाशः अपि पर्यायेण
कृतः। तृतीय तु पुरश्चरणप्रकरणं। पुरश्चरणप्रकरणम् अर्थात् मन्त्रसिद्धिः इति फलाभिसन्धिम् उद्दिश्य सप्तकोटिमहामन्त्रं तारकं जन्मतारकम् इति त्रिपुरास्थवराजे एकं वाक्यमस्ति। रुद्रयामळतन्त्रे त्रिपुरास्थवराजे एकं वाक्यमस्ति। सर्वेषां वयं सर्वे अङ्गन्यासं क्रमे स्वाहा नमः स्वाहा वषट् हुं वौषट् फट् इति मन्त्रेण वयम् अङ्गन्यासं कृतवन्तः। एकं मन्त्रं स्वाहा इति अन्ते एककोटिमन्त्राः सन्ति। उदाहरणः अस्मत् वल्लभगणपतिमन्त्रः। इदानीमेव षट्कोटिमन्त्रः सन्ति। तत्पश्चात् उदाहरणः नवाक्षरीमन्त्रः। षट्कोटिमन्त्रः नाम तस्य कोटिवारं जपं कुर्यात् वा? कोटिमन्त्राणि सन्ति। इदानीमेव प्रमाणं सप्तकोटिमहामन्त्रं तारकं जन्मतारकं तद्विवरणमेव। अनेकानि मन्त्राणि सन्ति। तद् जपसङ्ख्यायाम् उद्दिश्य तद्दशांश हवन, तद्दशांश तर्पण, तद्दशांश मार्जन, तद्दशांश ब्राह्मणभोजनानि विदितव्यं। प्रक्रियेमध्ये किञ्चित् मन्त्रेषु तर्पणमार्जनम् एकविधमेव सन्ति, परन्तु तान्त्रिकविषये पृथक् पृथक् एव। अत्र केवलं होमः तर्पणं तावदेव वर्तते। होमः जपसङ्ख्यायां दशांशं होमः, हवनसङ्ख्यायां दशांशं तर्पणः, तद्दशांशं मार्जनः, तद्दशांशं ब्राह्मणभोजनः इति पुरश्चरणखण्डे तु जवलक्षणमीरितं होमघट्टे त्वया प्रोक्तो होमद्रव्यविधिक्रमः इति ब्रह्माण्डपुराणे ललितासहस्रनाम उत्तरभागे फलश्रुतिः पूर्वभागे प्रथमखण्डे पूर्वभागे इदानीं श्लोकम् अस्ति, विराजते। तृतीयः तु तुरीयः अन्तिमप्रकरणं तु स्तोत्रप्रकरणमेव। इदानीमेव पञ्चपारायणानि सन्ति। तत्प्रकारश्च खड्गमाला अथवा शुद्धमाला, तत्पश्चात् आम्नायस्तोत्रं, तत्पश्चात् ललितानामसहस्रं। तुरीयः तु सर्वपूर्तिकरं स्तवम् अथवा ललितात्रिशतीस्तोत्रं। पञ्चमः तु त्रिपुरास्तवराजम्। इदानीं प्रमाणः रुद्रयामळे आम्नायस्तोत्रे 32-33 श्लोकेषु तत्तत् सिद्धिं च सहस्रं जपेत् साधकपुङ्गवः। जपान्ते शुद्धमाला च आम्नायस्तोत्रमुत्तमं, ललितानामसहस्रं सर्वपूर्तिकरं स्तवं, स्तवराजं च पञ्चैते भक्तः प्रतिदिनं पठेत् इति। इदानीमेव स्तोत्रप्रकरणे पञ्चपारायणानि सन्ति। पञ्चपारायणविषये एतानि पारायणानि बहु सुलभः, परन्तु उज्जीवनार्थं साधकस्य उद्धारणार्थं बहु उचितमार्गः। देव्या अम्बा तु भक्तानुग्रहकारणपरिगृहीतदिव्यमङ्गलविग्रहः इति। कृपावर्षणकारणादेव सर्वेषु स्थलेषु सर्वपीठेषु अगणित अपचारान् सहित्वा कृपावर्षणं कृतवती। सा इदानीं लाभकरसाधनानि श्रुत्वा बहु सन्तोषम् अनुभवति च। किमर्थं? प्रमाणं ललितासहस्रनामे अपि अस्ति। स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभव इति प्रतिपन्मुख्यरागान्ततिथिमण्डलपूजिता। इदानीं बहूनि नामानि सन्ति। श्रुतिसीमन्तसिन्दूरीकृतपादाब्जधूलिका इति बहूनि नामानि गृह्णाति, अतीव सन्तोषम् अनुभवति।
तस्मात् कारणात् केवलं भक्ति मुमुक्षुत्वम् अस्ति चेत् सर्वेषु वर्णेषु न देशकालनियमः न शौचाशौचविनिर्णयः परं संकीर्तनादेव देवीं सन्तोषम् अनुभवति। यत् एकं श्लोकमस्ति, यत्रास्ति भोगो न च तत्र मोक्षः, यत्रास्ति मोक्षो न च तत्र भोगः, श्रीसुन्दरी साधकपुङ्गवानाम् अथवा सेवनतत्पराणां भोगश्च मोक्षश्च करस्त एव इति एकं श्लोकं पद्मपुराणे अस्ति। प्रत्यक्षेण प्रदर्शितम् अनुभवरीत्या वयं गुरुरूपेण विमलारूपिणी शक्तिस्वरूपिणी दर्शनीय गुरुस्वरूपिणी गुरुगुणिनी गुहारिणी युक्ते गुरुमूर्ते त्वां नमामि कामाक्षि इति स्मृत्वा यथाधीतं यथामति अहम् उक्तवान् इति विरमामि। चतुर्भिरपि विशिष्टाः एव